संस्कृतं भाषामात्रं नास्ति खलु अपितु भारतीय संस्कृतेः परम्परायाः आदर्शाणाञ्च कार्ष्ण्यं वर्तते। अतः सर्वे भवन्तु सुखिनः, वसुधैव कुटुम्बकम् इत्यादिषु भावनासु संस्कृतेः औदार्यस्य महनीयतायाश्च दिग्दर्शनं भवति। अतिथिदेवो भव, एतादृशाः आदर्शाः संस्कृते एव परिलक्ष्यन्ते। रामायणं कर्तव्यकर्म शिक्षयति, त्याज्यं कर्म महाभारते अतीव रोचकतया वर्णितम्। अस्यां भाषायां सर्वेषां विषयाणां ज्ञानं समुपलभ्यते। ज्ञानानां निधानं वेदा अपि अस्यां देववाण्यां संरक्षिताः सन्ति। प्राचीनकालादारभ्य इदानीं यावत् बहुलायासेन पूज्यपादैः विद्वद्भिः भाषेयं संरक्षिता संवर्धिता खलु। परं कालक्रमेण अस्याः वक्तारो श्रोतारो अध्येतारश्च न्यूनतां ययुः। एतस्याः संवर्धनाय जीवनाय प्रसाराय च प्रथमं विश्वसंस्कृतदिनं एकोनसप्तत्यधिकैकोनविंशतिशततमे वर्षे श्रावणमासस्य पूर्णिमायां तिथौ महतः वैयाकरणस्य महर्षेः पाणिनेः जन्मदिवसस्यावसरे आयोजितम्। तस्यामेव शृङ्खलायां वयं सर्वे संस्कृतभाषायाः वैजयन्तीं विश्वेस्मिन् जगति दोधूयेत इति भावनाः संकलय्य अत्र एकत्रिताः स्म। अतः अस्य कार्यक्रमस्य शृङ्खलां प्रवर्धयितुम् अहं सरस्वतीवन्दनाय स्वनृत्येण यः प्रस्तौति शैलीजीम् अहम् आह्वयामि।